శ్రీమన్నారాయణీయం 36వ దశకం పరశురామావతార వర్ణనము. అత్రేహే పుత్రతయా పురా త్వమనసూయాయాం హి దత్తాభిద్ధో జాతశిష్య నిబంధతం ధృతమనాః స్వస్థశ్చరన్ కాంతయా దృష్టో భక్తతమేన हैहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय दधिथ स्वेनैव चान्ते वधम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषि दधाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरधाः सम्मदम् लब्धाम्नाय गणश्चतुरर्धशमया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रति पितुः क्रोधाकुलस्याज्यया ताताज्ञातिगसोदरैः सममिमां चित्वाथ शान्तात् पितुः तेषां जीवनयोगमापितवरम् माता च ते दाद्वरान् पित्रा मातृमुदेस्तवाहृत वियद्धेनो निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदे महास्त्रादिकं प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्त्वाश्रमम् आखेटोपगतोऽर्जुनः सुरगवे सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवं न्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिप्राणक्षेप सरोषगोहत च मूचक्रेण वत्सो हृतः शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् बिभ्रद्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सहवाहयन्त्रुकरथं माहिष्मते माविशन् वाग्भिर्वत्समदा सुशिक्षितिपथौ सम्प्रास्तुताः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षैहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्विजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदल निःशेषसैन्योत्करो भीतिप्रधृतनष्टशिष्ट तनयस्त्वामापतद्धेहयः लीलावारितनर्मदा जलवललङ्केशगर्वापः श्रीमद्बाहु सहस्रमुक्तबहुशस्तास्त्रं निरुन्धन्नमुं चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चित्तसर्वदोषमवधीः सोगात् परं ते पदम् भूयो मर्षितहैहयात्मजगणैस्ताते हते
रेणुकाम् आज्ञानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निक्षत्रियां मेदिनीम् तातो जीवनकृन्नृपालककुलं त्रिसप्तकृत्वो जयन् सन्तर्प्यातसमन्तपञ्चकमहारक्तहृदैघे पितॄन् यज्ञेक्ष्मामपि कास्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्तास्त्राणि महेन्द्रभूभृति तपस्तन्वन् पुनर्मज्झिताम् गोकर्णावधिसागरेण धरणीं दृष्ट्वार्धितस्तापसैः ध्यातेश्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणाः दुस्सार्योद्धृतकेरळो भृगुपते वातेश సంరక్ష మాం. పరశురామావతారము అను 36వ దశకం సమాప్తం. నవమ స్కంధ పరిచ్ఛేదం సమాప్తం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద.